लघुसिद्धान्तकौमुदी। ॐ शांति शांति शांति। लह कर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण सकर्मकेभ्यः धातुभ्यः कर्मणि कर्तरि च लकाराः विहिताः। तथैव अकर्मकेभ्यः धातुभ्यः कर्तरि भावे च लकाराः विहिताः। तन्मध्ये एतावत्पर्यन्तं वयं कर्तरि धातुभ्यः लकाराणां विचारं कृतवन्तः। लकाराः यदा कर्तृवाच्ये भवन्ति तस्य विचारं वयं कृतवन्तः। इतः अग्रे भावे कर्मणि च यदा लकाराः भवन्ति तदा किं परिवर्तनं तत्र पूर्वस्मात् भवति। तदा उक्तं भावे कर्मवाच्ये च सर्वेभ्यः धातुभ्यः आत्मनेपदं भवति। तथा च भावकर्मवाचके सार्वधातुके प्रत्यये परे सति धातोः यक् इति प्रत्ययः भवति। अनेन प्रकारेण परिवर्तनद्वयम् अत्र उक्तम्। इतोपि अन्यानि अपि परिवर्तनानि अत्र सन्ति। इत्युक्ते कर्तृवाच्ये कीदृशाः नियमाः, कर्मवाच्ये भाववाच्ये च कीदृशाः नियमाः, तेषां विषये वयं ह्यः वार्तां विचारं कृतवन्तः। भाववाच्ये वा कर्मवाच्ये कर्तरि तृतीया विभक्तिर्भवति, कर्मणि प्रथमा विभक्तिर्भवति। तृतीयः नियमः क्रिया कर्माणम् अनुसरति वा कर्म अनुसरति, क्रिया कर्मणः अनुसरणं करोति। चतुर्थः नियमः वर्तते सर्वे धातोः प्रत्ययानां च मध्ये यक् प्रत्ययः भवति। अत्र सार्वधातुके यक् इति सूत्रेण अयमपि प्रत्ययः सर्वदा न भवति, अपितु केवलं भावकर्मवाचके सार्वधातुकप्रत्यये परे सत्येव भवति। चतुर्षु एव लकारेषु अयं यक् इति प्रत्ययः भविष्यति। अन्तिमः नियमः सर्वेभ्यः धातुभ्यः आत्मनेपदमेव भवति, कर्मवाच्ये भाववाच्ये च। भाव इत्युक्ते किम् इति तथा च कर्मवाच्यस्यापि वयं ह्यः विचारं तु कृतवन्तः एव, उदाहरणानि दृष्टवन्तः। प्रथमपुरुषीयं यदि कर्म वर्तते चेत् क्रियायाम् अपि प्रथमपुरुषः एव भवति। रामः गीतं शृणोति, रामः गीतं शृणोति। रामेण गीतः श्रूयते इति भवति। कर्ता वर्तते रामः, तत्र तृतीया विभक्तिर्भवति रामेण। गीतम् इत्यत्र द्वितीया विभक्तिः आसीत्, तत्र प्रथमा विभक्तिर्भवति गीतः, रामेण गीतः। श्रुश्रवणे धातुर्वर्तते। अस्मात् कर्मवाच्ये किं भवति, आत्मनेपदमेव भवति श्रू। श्रुवः श्री च, श्रु धातोः स्थाने किं श्री आदेशः भवति, किन्तु कदा भवति तत्र शृणोति सार्वधातुकप्रत्यये परे भवति। अत्र तु न भविष्यति, यतः अत्र यक् भवति। आत्मनेपदस्य त प्रत्यये परे सति अत्र मध्ये किं भवति, यक्। अयं यक् प्रत्ययार्धातुकः वर्तते। अस्मिन् यक् इति आर्धातुके प्रत्यये परे सति श्रु धातु श्री इति आदेशः न भवति। श्रु धातुर्वर्तते। कः धातुः, श्रु। अकृत् सार्वधातुकयोर्दीर्घः इति सूत्रेण अत्र दीर्घः भवति। श्रूयते, रामेण गीतः श्रूयते, रामेण गीतौ श्रूयेते, रामेण गीताः श्रूयन्ते इति। किन्तु मध्यम पुरुषः कदा भवति, अस्य विचारं वयं न कृतवन्तः। मध्यम पुरुषस्य विधायकं सूत्रं किम्, युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः।
तिङ्वाच्यकारकवाचिनि युष्मदि प्रयुज्यमाने प्रयुज्यमानेऽपि च मध्यमः। तिङ्गः वाच्यं यत् कारकं तस्यैव वाचकं यद् युष्मद् तस्य युष्मद् शब्दस्य प्रयोगे सति प्रयोगे असति अपि धातोः मध्यमपुरुषः भवति। यथा अहं त्वां पश्यामि, अहं त्वां पश्यामि। अत्र युष्मद् शब्दः वर्तते, कर्म वर्तते युष्मद्, अहं त्वां पश्यामि। अत्र किं मध्यमपुरुषः जातः इति तु न, अत्र तु मध्यमपुरुषः अभवत्। मध्यमपुरुषस्य कर्तृवाच्य यदि वयं विचारं कुर्मः चेत् त्वं मां पश्यसि, त्वं मां पश्यसि, अत्र मध्यमपुरुषः अभवत्। किमर्थं? पश्यसि इत्यत्र दृशधातोः यः तिङ् प्रत्ययः तस्य वाच्यं किं वर्तते? तस्य वाच्यः वर्तते कर्ताकारकः, युष्मत्पदवाच्य त्वं। यथा युष्मत्पदवाच्यः भवतु अजयः, भवतु सन्तोषः, भवतु सागरः, युष्मत्पदवाच्यः, कारकः वर्तते अजयः। तस्यैव वाचकः कः शब्दः अस्ति? युष्मद् शब्दः। तिङ् प्रत्ययस्य वाचकः वाच्यः कर्ता वर्तते अजयः, तस्य वाचकः युष्मत् शब्दः वर्तते। त्वं मां पश्यसि, त्वम् इत्यत्र त्वं शब्दस्य अर्थः वर्तते अजयः। तिङ् पश्यसि इत्यत्र यः तिङ् प्रत्ययः वर्तते तस्यापि वाच्यार्थः कः वर्तते? अजयः वर्तते। इत्युक्ते तिङ्गः वाच्यभूतः यः कारकः कर्ताकारकः तस्यैव वाचकः युष्मत् शब्दः वर्तते। अत्र तिङि युष्मत् शब्दे च सामानाधिकरण्यं वर्तते। तिङि युष्मत् शब्दे च सामानाधिकरण्यम् इत्युक्ते एकार्थबोधकत्वं। तिङ्गः वाच्यः यः कारकः तस्यैव वाचकः युष्मत् शब्दः वर्तते। उभयोः अर्थः समानः। यदा एतादृशी स्थितिर्भवति तदा तत्र धातोः मध्यमपुरुषः प्रयुज्यते। त्वं मां पश्यसि, त्वं मां पश्यसि। अत्र यदि वयं कर्मवाच्ये मध्यमपुरुषस्य विचारं कुर्मः चेत् अत्र कर्ता युष्मत्पदवाच्यः न अपेक्षितः, अत्र कर्म युष्मत्पदवाच्यः स्यात्। तिङ्गः वाच्यभूतं यत् कर्मकारकं तस्यैव वाचकं कः स्यात्? तस्यैव वाचकः युष्मत् शब्दः स्यात्। यथा सः त्वां पश्यसि, किं तत्र वर्तते? सः त्वां पश्यति इति भवेत्। भवतु अनेन प्रकारेण अपि सः त्वां पश्यति। कर्तृवाच्ये किं रूपं वर्तते? सः त्वां पश्यति। इदानीं कर्मवाच्ये अस्य परिवर्तनं कर्तव्यं। सः तृतीया विभक्तिर्भवति कर्तरि, तेन कर्म वर्तते त्वां, तत्र प्रथमा विभक्तिः त्वं, तेन त्वं, ज्ञायते तत्? तेन त्वं। दर्शनार्थे कः धातुर्वर्तते? दृश् धातुर्वर्तते। दृश्। अत्र दृश्यधातोः मध्यमपुरुषः भविष्यति। दृश्यधातोः मध्यमपुरुषः भविष्यति, यतः तिङ्गः वाच्यभूतं किं कारकं वर्तते? अत्र कर्मकारकं। तिङ्गः वाच्यभूतं किं कारकं? कर्मकारकं। तस्यैव वाचकः कः शब्दः? युष्मत् शब्दः। तिङ्गः वाच्यभूतं यत् कर्मकारकं तस्यैव वाचकः वर्तते युष्मत् शब्दः, तस्य अत्र प्रयोगः वर्तते। सः त्वां पश्यति, अत्र तेन त्वम्। इदानीं कर्म मध्यमपुरुषीयं वर्तते, अतः क्रियायाः अपि मध्यमपुरुषस्य प्रयोगः भविष्यति। दृश्यसे, तेन त्वं दृश्यसे, ताभ्यां त्वं दृश्यसे, तैः त्वं
दृश्यसे तेन युवां दृश्येते तेन यूयं दृश्यद्वे दृश्यद्वे तेन यूयं दृश्यद्वे। अत्र कर्म मध्यम पुरुषीयम्, अतः क्रियायाम् अपि मध्यम पुरुषः भवति, धातोः अपि मध्यम पुरुषस्य प्रयोगः भवति कर्मवाच्ये। तथैव उत्तम पुरुषः कदा भवति? यथा सः मां पश्यति, सः मां पश्यति, सः अस्मिन् कर्तरि तृतीया विभक्तेः योजनायां सत्यां तेन माम् इत्यत्र प्रथमा विभक्तिर्भविष्यति, कर्मणि प्रथमा विभक्तिर्भवति कर्मवाच्ये। तेन अहम् इदानीं दृशधातोः उत्तम पुरुषस्य प्रयोगः कर्तव्यः। यतः कर्म उत्तम पुरुषीयं वर्तते, क्रियायामपि उत्तम पुरुषः भविष्यति अस्मद्युत्तमः इति सूत्रेण। तत्र दृशधातोः कर्मवाच्ये किं भवति? आत्मनेपदमेव भवति। कर्म प्रथम पुरुषीयम्, अतः धातोः अपि मध्यम प्रथम पुरुषः एव भविष्यति। दृश्ये तेन अहं दृश्ये, तैः अहं दृश्ये, ताभ्याम् अहं दृश्ये, सर्वैः अहं दृश्ये, येन अहं तेन अहं येन अहं दृश्ये। किन्तु तेन आवां दृश्यावहे, तेन आवां दृश्यावहे, तेन वयं दृश्यामहे इति। कर्म यदि प्रथम पुरुषीयम् अर्थात अस्मत्पदवाच्यं, तदा धातोः उत्तम पुरुषस्य प्रयोगः भवति। कर्म यदि युष्मत्पदवाच्यं, तदा धातोः मध्यम पुरुषस्य प्रयोगः भवति। कर्म यदा प्रथम पुरुषे वर्तते, तदा धातोः प्रथम पुरुषस्य प्रयोगः भवति। किन्तु अयं नियमः कर्मवाच्ये एव भवितुं शक्नोति। भाववाच्ये तिङ्गः वाच्यं किं वर्तते? भावः। तिङ्गः वाच्यं किं? भावः। भावः इत्युक्ते भावशब्दस्य कः अर्थः? लिखितमत्र भावः क्रिया। भावशब्दस्य कः अर्थः वर्तते? क्रिया। क्रियायाः बोधनं तु धातुना एव क्रियते। भुवादयो धातवः, क्रियावाचिनो भुवादयः धातुसंज्ञकाः स्युः। क्रियायाः बोधनं धातुना एव क्रियते, तस्याः बोधनाय प्रत्ययानां का आवश्यकता इति शंका जायते। टिप्पण्यां अयं सर्वः विचारः वर्तते। धातुना एव क्रियायाः बोधनं क्रियते चेत् लकारः व्यर्थः इति शंकायाम् उत्तरं वर्तते, लकारेण धात्वर्थभूतस्य भावस्य क्रियायाः अनुवादः क्रियते। लकारेण किं क्रियते? अनुवादः क्रियते। धातुना एव स्वस्य अर्थभूतस्य क्रियायाः बोधनं क्रियते। धातुना एव स्वस्य अर्थभूतस्य क्रियायाः बोधनं क्रियते। तर्हि लकारस्य का आवश्यकता? उच्यते लकारेण धात्वर्थस्य क्रियायाः अनुवादः क्रियते। का आवश्यकता वर्तते अनुवादस्य? यदि अनुवादः न क्रियेत चेत् केवलं धातोः पदसंज्ञा भविष्यति? धातुः तु प्रकृतिर्वर्तते। न केवलं प्रकृतेः प्रयोगः भवति, न केवलं प्रत्ययानां प्रयोगः भवति। केवलं प्रकृति न प्रयोक्तव्या, न केवलं प्रत्ययः प्रयोक्तव्यः इति नियमः वर्तते। न पदं न अपदं न प्रयुञ्जीत। पदसंज्ञा न भवति चेत् तस्य प्रयोगः न कर्तव्यः इति नियमः वर्तते व्याकरणशास्त्रे। अतः धातुना यद्यपि स्वार्थभूतस्य क्रियायाः बोधनं क्रियते, ततोपि पदसंज्ञार्थं धातोः लकारः क्रियते। तेन च लकारेण किं क्रियते? धात्वर्थस्य क्रियायाः अनुवादः क्रियते। लकारेण किं क्रियते? धात्वर्थभूतस्य क्रियायाः अनुवादः क्रियते। मूले लिखितमस्ति अग्रे
सा च भावार्थकलकारेण अनुद्यते। सा का क्रिया क्रिया, या क्रिया वर्तते धातु अर्थभूता, सा क्रिया सः भावः भावार्थकलकारेण, भावः अर्थः यस्य लकारस्य, सः लकारः भावार्थलकारः भावार्थकः, भावार्थकश्चासौ लकारश्च भावार्थकलकारः तेन। भावार्थकलकारेण सा अनुद्यते, तस्याः अनुवादः क्रियते। सा का क्रिया क्रिया अनुद्यते। अस्तु, क्रियायाः अनुवादः क्रियते, किन्तु तर्हि तत्र क्रियायां प्रथमपुरुषः भवति, मध्यमपुरुषः भवति, उत्तमपुरुषः वा इति पुनरपि अत्र जिज्ञासा जायते। अनुवादः भवतु नाम, ततोपि भाववाच्ये प्रथमपुरुषस्य प्रयोगः भवति, मध्यमपुरुषस्य प्रयोगः भवति, उत्तमपुरुषस्य वा प्रयोगः भवति, वा सर्वेषां पुरुषाणां प्रयोगाः भवन्ति। तर्हि अस्य समाधानं वर्तते, भाववाच्ये धातोः मध्यमपुरुषस्य उत्तमपुरुषस्य वा प्रयोगाः न भवन्ति। मध्यमपुरुषस्य प्रयोगः न भवन्ति। किमर्थं न भवति? भाववाच्ये लकारस्य वाच्यं किं वर्तते? कर्ता भाववाच्ये लकारस्य वाच्यं भावः, लकारस्य वाच्यं भावः वर्तते। लकारस्य वाच्यं भावः। युष्मद् अस्मद् शब्दस्य वाच्यः भावः वर्तते वा? न। युष्मद् शब्दस्य अस्मद् शब्दस्य वा वाच्यं कर्ताकारकः कर्मकारकं वा? क्रिया युष्मद् शब्दस्य वाच्यभूता वर्तते, अस्मत् शब्दस्य वाच्यभूता वर्तते न वर्तते। युष्मद् अस्मत् शब्दस्य वाच्यं यद् कारकं तस्य वाचकं यदि तिङ् वर्तते, वा तिङ्गः वाच्यं यद् कारकं तस्य वाचकं युष्मद् अस्मद् यदि भवतः, तदा धातोः मध्यमपुरुषस्य उत्तमपुरुषस्य वा प्रयोगः भवति। अत्र ध्यानं दातव्यं। यदि युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः इति सूत्रस्य अर्थः सम्यक् बुद्धौ भवेत् चेत् अत्र गतिर्भवेत् काचन, अन्यथा बुद्धौ किमपि विषयः न आगच्छेत्। मध्यमपुरुषः कदा भवति? यदा लकारस्य युष्मद् शब्देन समानाधिकरण्यं वर्तते। लकारस्थाने आदेशभूतस्य तिङः यदा युष्मद् शब्देन समानाधिकरण्यं, तदा धातोः मध्यमपुरुषस्य प्रयोगः भवति। समानाधिकरण्यम् इत्युक्ते एकार्थबोधकत्वं। तिङः यः अर्थः स एव अर्थः यदि युष्मद् शब्दस्य स्यात्, तदा युष्मद् शब्दः तिङ् प्रत्ययश्च किं भवति? समानाधिकरणौ भवतः। उभयोः वाच्यं यदि समानं, तदा युष्मद् शब्देन सह समानाधिकरणतिङ् वर्तते, तिङ्गा सह समानाधिकरणः युष्मद् वर्तते, तदा भवति धातोः मध्यमपुरुषस्य प्रयोगः। किन्तु भाववाच्ये तिङ्गः वाच्यं किं? भावः क्रिया। तिङ्गः वाच्यं किं वर्तते? भावः वर्तते। तथा च युष्मद् शब्दस्य वाच्यं भावः वर्तते न। युष्मद् शब्दे भाववाचकत्वं नास्ति, अस्मद् शब्दे भाववाचकत्वं नास्ति, लकारे भाववाचकता वर्तते। तर्हि लकारस्य युष्मद् अस्मद् शब्दयोः अर्थः समानः वर्तते, समानः अर्थः नास्ति, इत्युक्ते समानाधिकरणता न वर्तते। समानाधिकरणत्वाभावात् भाववाच्ये किं भवति? धातोः मध्यमपुरुषस्य उत्तमपुरुषस्य प्रयोगाः न भवन्ति। पश्यन्तु, अग्रे पङ्क्त्यां लिखितः वर्तते, युष्मद् अस्मद्भ्यां समानाधिकरण्याभावात्। युष्मद् शब्देन सह अस्मद् शब्देन च सह समानाधिकरणत्वाभावात्। समानाधिकरणत्वं किं? किं श्रुतं? युष्मद् अस्मद् शब्दाभ्यां सह समानाधिकरणत्वम् इत्युक्ते एकार्थबोधकत्वं। लकारे
युष्मदस्मद् शब्दाभ्यां सह एकार्थबोधकत्वं नास्ति। तदेव अत्र लिख्यते युष्मद् अस्मद्भ्यां सामानाधिकरण्याभावात्। युष्मद् अस्मद् शब्दाभ्यां सह सामानाधिकरण्यं न वर्तते। तिङः लकारस्य एकार्थबोधकत्वम् आभ्यां सह वर्तते। युष्मदस्मत् शब्दाभ्यां न वर्तते। युष्मदस्मत् शब्दयोः वाच्यं भावः वर्तते नास्ति, भावः नास्ति। लकारस्य वाच्यं भावः वर्तते। अतः उभयोः एकार्थबोधकता न वर्तते। युष्मद् अस्मद् शब्दौ लकारश्च अनयोः एकार्थबोधकता नास्ति। युष्मदा सह एकार्थबोधकता न वर्तते, अतः मध्यमपुरुषः न भवति। अस्मद् शब्देन सह एकार्थबोधकता न वर्तते, अतः उत्तमपुरुषः न भवति। लिख्यते पश्यन्तु युष्मद् अस्मद् भ्यां सामानाधिकरण्याभावात्। युष्मद् शब्देन अस्मत् शब्देन च सह एकार्थबोधकता अभावात् समानाधिकरणत्वाभावात् किं भवति? मध्यमपुरुषः भवति, उत्तमपुरुषः वा भवति? न मध्यमपुरुषः भवति न उत्तमपुरुषः भवति, तर्हि प्रथमपुरुषः एव भवति। अत्र भाववाच्ये धातुभ्यः प्रथमपुरुषः एव भवति। अस्तु, प्रथमपुरुषे अपि कति वचनानि सन्ति? त्रीणि वचनानि सन्ति। एकवचनं, द्विवचनं, बहुवचनं च। तत्रापि भाववाच्ये द्विवचनं बहुवचनं न भवति, द्विवचनमपि न भवति, बहुवचनमपि न भवति। यतः द्वित्वं त्रित्वं संख्या वर्तते। संख्या कुत्र तिष्ठति? संख्या द्रव्ये वर्तते। लिङ्गसंख्या अन्वयित्वं द्रव्यत्वम्। अत्र व्याकरणशास्त्रानुसारेण द्रव्यस्य लक्षणं वर्तते लिङ्गसंख्या अन्वयित्वं। लिङ्ग अन्वयित्वं, संख्या अन्वयित्वं, लिङ्गेन यद्युक्तं संख्यया यद्युक्तं तद्भवति द्रव्यम्। अत्र तिङः वाच्यभूता का वर्तते? भाववाच्ये क्रिया। क्रिया द्रव्यमस्ति? नास्ति। क्रिया द्रव्यं नास्ति। क्रिया कः पदार्थः वर्तते? कर्मपदार्थः वर्तते। यदि न्यायशास्त्रानुसारेण वयं चिन्तयामः, द्रव्यं, गुणाः, कर्माणि, सामान्यं, विशेषाः, समवायः, अभावाश्च। द्रव्य गुण कर्म सामान्य विशेष समवाया भावाः सप्तपदार्थाः। क्रिया द्रव्यं न वर्तते, क्रिया द्रव्यं नास्ति। अतः क्रियायां संख्या तिष्ठेत्? क्रियायां संख्या न वर्तते। यदि संख्या न भवेत् चेत् द्विवचनं कथं तत्र भवेत्? बहुवचनं कथं भवेत्? तदेव उच्यते तिङ्वाच्यक्रियायाः अद्रव्यरूपत्वेन। तिङः वाच्यभूताया क्रिया तस्याः अद्रव्यरूपत्वेन, तस्याः द्रव्यरूपत्वाभावेन तत्र द्रव्यरूपता न वर्तते। ज्ञायते तत्? द्रव्यरूपता नास्ति इत्युक्ते क्रिया द्रव्यरूपा न वर्तते। यथा घटः द्रव्यं वर्तते, पुस्तकं द्रव्यं वर्तते, इयं जङ्गमवाणी द्रव्यं वर्तते, अस्माकं शरीरं द्रव्यं वर्तते, गङ्गायाः जलं द्रव्यं वर्तते, किन्तु क्रिया द्रव्यरूपा न वर्तते। अतः तत्र द्वित्व बहुत्व संख्या न तिष्ठति। तेन द्विवचनस्य बहुवचनस्य वा प्रयोगः भवेत् भाववाच्ये? तिङ्वाच्यक्रियायाः अद्रव्यरूपत्वेन तिङः वाच्यभूताया क्रिया तस्याः द्रव्यरूपत्वाभावेन द्वित्वादि अप्रतीतेः। तत्र द्वित्व त्रित्व एतासां संख्यानां प्रतीतिर्भवेत्? एतासां संख्यानां तत्र प्रतीत्यभावात् तेषां तत्र प्रतीतिर् संख्यायाः तत्र प्रतीतिर् न भवति। द्वित्वस्य त्रित्वस्य संख्याया तत्र प्रतीतिर्न भवति। संख्याया अनुभवः कुत्र भवति? द्रव्ये एव भवति। क्रियायां संख्या न तिष्ठति। अतः द्वित्वस्य प्रतीतिर् तत्र न भवति, बहुत्वस्य प्रतीतिर् तत्र न भवति,
अतः न द्विवचनादि, अतः द्विवचनं बहुवचनमपि तत्र न न भवति। तर्हि पश्यतु, भाववाच्ये धातोः मध्यम पुरुषः न भवति, उत्तम पुरुषः न भवति। न भवति, प्रथम पुरुषः भवति। प्रथम पुरुषे अपि वचनत्रयं, तत्र द्विवचनम् अपि न भवति, बहुवचनम् अपि न भवति। इदानीं किम् अवशिष्टं? प्रथमपुरुषस्य एकवचनम् एव अवशिष्टं। पुनरपि अत्र शङ्का जायते, यदि क्रिया द्रव्यं न वर्तते, अतः तत्र द्वित्वं बहुत्वं संख्या नास्ति, तर्हि एकत्वं संख्या तिष्ठेत वा? एकत्वमपि संख्या एव। यदि द्वित्वं संख्या न वर्तते तर्हि एकत्वं संख्या कथं तिष्ठेत्? यदि च एकत्वं न स्यात् तदा एकवचनस्यापि प्रयोगः न भवेत् इति शङ्का जायते। ज्ञायते शङ्का? तर्हि तस्य किम् उत्तरं वर्तते? उत्तरं वर्तते, एकवचनमेव उत्सर्गतः सामान्यरूपेण एकत्वं सर्वत्र तिष्ठति। एकत्वं सामान्यरूपेण सर्वत्र तिष्ठति। द्रव्ये एव एकत्वम् इति तु न, सर्वत्र एकत्वम् अस्ति एव, सर्वत्र तिष्ठति एकत्वं। किन्तु एकवचनमेव उत्सर्गतः, अत्र एकवचनमेव भवति। उत्सर्गतः इत्युक्ते सामान्यरूपेण सर्वत्र एकत्वस्य विद्यमानत्वात् तिङ्वाच्य क्रिया यदा भवति तत्रापि धातुः प्रथमपुरुषस्य एकवचनस्य प्रयोगः भवत्येव। एतत् ज्ञायते वा? द्वित्वसंख्या न वर्तते क्रियायां, बहुत्वसंख्या, त्रित्वचतुष्ट्वादिसंख्या न वर्तते, किन्तु एकत्वसंख्या तत्र अस्ति एव। एकत्वसंख्या तत्र विद्यते एव। एकत्वसंख्या कथं तत्र वर्तते? सामान्यरूपेण सा तु सर्वत्र तिष्ठति एव। यथा यावन्तः शब्दाः वर्तते क, ख, ग, घ, एतेषां शब्दानां वयम् उच्चारणं कुर्मः, तत्र अकारस्य प्रतीतिर्भवति न वा? सर्वत्र अकारः तत्र सामान्यरूपेण सर्वत्र वर्तते। अथवा यावन्तः विशेषक्रियावाचकाः धातवः, विशेषक्रियावाचकाः यावन्तः धातवः, तत्र सामान्यक्रिया विद्यते न वा? पश्यति अस्य अर्थः दर्शनं करोति, पठति पठनं गच्छति गमनं करोति। यथा क्री धातोः अर्थभूता क्रिया सर्वत्र विशेष क्रियावाचकेषु धातुषु अपि सा क्रिया सामान्यरूपेण तिष्ठति एव, तथैव एकत्वं सर्वत्र विद्यते एव, सर्वत्र अस्ति एकत्वम्। अतः भाववाच्येपि धातोः एकवचनं भवत्येव। ज्ञायते तत्? किन्तु पुनः विचारः अस्माभिः कर्तव्यः, धातोः कर्मवाच्ये लकाराः कदा भवन्ति, धातोः भाववाच्ये लकाराः कदा भवन्ति इत्युक्ते कीदृशेभ्यः धातुभ्यः भाववाच्ये लकाराः भवन्ति, कीदृशेभ्यः धातुभ्यः कर्मवाच्ये लकाराः भवन्ति? अस्य उत्तरं जानन्ति भवन्तः? कीदृशेभ्यः धातुभ्यः कर्मवाच्ये लकाराः भवन्ति? सकर्मकेभ्यः धातुभ्यः कर्मवाच्ये लकाराः भवन्ति। सकर्मकत्वं किम्? क्रियासहित्वं क्रियासहितत्वं सकर्मकत्वं। कर्मणा सह वर्तते इति सकर्मकः, तस्य भावः सकर्मकत्वम् इति तु तस्य समासानुसारेण अर्थः। तस्य लक्षणं किं? सकर्मकत्वं किम्? यावत् दर्शनं तत् सम्यक् न कृतं। फलव्यधिकरणव्यापारवाचकत्वं सकर्मकत्वं। धातोः अर्थद्वयं वर्तते, फलं व्यापारश्च इति अर्थद्वयं। तत्र यदा इदम् अर्थद्वयं फलं व्यापारश्च एकस्मिन्नेव कर्तरि वर्तते, तदा सः धातुः अकर्मकः भवति। फलं यत्र व्यापारः तत्रैव भवेत् इत्युक्ते फलाधिकरणे एव व्यापारः, फलाधिकरणे एव व्यापारः यदि भवेत् तर्हि तत्र यः धातुः सः अकर्मकः भवति। अकर्मक फलसमानाधिकरण व्यापारवाचकत्वम् अकर्मकत्वं, फलसमानाधिकरणं।
तथा किं वर्तते रामः शेते शयनं करोति शयनानुकूलः व्यापारः कुत्र भवति रामः रामे भवति शयनानुकूलव्यापारः इत्युक्ते तत्र यद् वर्तते शय्या तस्याः सम्यक् करणं पुनः तस्य उपरि लेटनं पुनः उपरि यद् राङ्कवम् इत्यादिकं ग्रहणं नेत्रयोः पिधानं विद्युतः अपि अवरोधः इत्यादीनि यानि कर्माणि वर्तन्ते तानि सर्वाणि रामः शयनस्य अनुकूलानि व्यापाराणि सन्ति वा शयनानुकूलः इति व्यापारः अयं व्यापारः कुत्र भवति रामे रामे भवति अस्तु क्रियायाः फलं किं वर्तते शयनक्रिया शयनक्रियायाः फलं किं विश्रामः शान्तिः समाधानं यद्भवति ग्लानेः श्रमस्य निवृत्तिः तत् फलं कुत्र भवति रामः तत् फलमपि रामे एव भवति शयनक्रियायाः फलं रामे शयनक्रियायाः अनुकूलः व्यापारः अपि रामे इत्युक्ते फलं यत्र व्यापारः अपि तत्र एव फलसमानाधिकरणव्यापारः समानाधिकरणत्वम् अत्र वर्तते तदधिकरणवृत्तित्वं फलाधिकरणवृत्तित्वं फलस्य अधिकरणे यः व्यापारः वर्तते फलस्य अधिकरणे यः व्यापारः वर्तते तस्य व्यापारस्य वाचकभूता यः वाचकभूत यः धातुः स धातुः अकर्मकः वर्तते रामः शेते सूर्यः प्रकाशते तत्र प्रकाशनक्रिया अपि सूर्ये एव भवति तस्य फलमपि तत्र एव वर्तते प्रशंसा इत्यादिकं वयं कुर्मः सूर्यः अस्माकं प्रकाशनं करोति प्रकाशस्वरूपः सूर्यः वर्तते इति फलमपि तत्र एव प्रकाशनानुकूलव्यापारः अपि सूर्ये एव भवति घटः नश्यति अदर्शनात्मकः व्यापारः कुत्र वर्तते घटे एव तस्य फलम् अपि घटे एव वर्तते फलं किं तत्र पूर्वं यथा जलग्रहणात्मकं यत्किमपि कार्यम् अस्माकं भवति स्म तदिदानीं न भवति पूर्वं यथा तस्य वयम् आदरं कुर्मः स्म तथैव इदानीं न कुर्मः घटः त्रुटितः भवति नष्टः भवति तदा तस्य अवयवान् वयं स्थापयामः वा प्रक्षिपामः पूर्ववत् तस्य आदरः न क्रियते अस्माभिः इत्युक्ते तत्र यत् फलं आदराभावात्मकमेव फलं तत् एतदेव मन्यतां तदपि तत्रैव तिष्ठति घटे एव इदानीं तु घटः नास्ति इदानीं यदा घटः भूतकालीना वृत्त्या तथैव तत्र विचारः क्रियते घटः नश्यति इति तत्र पूर्वकाले घटः आसीत् न वा नाशक्रियाया कर्ता भूतः स घटः वर्तते इदानीं नष्टः किन्तु यथा भाविनी वृत्तिर्वर्तते तथैव अतीता अपि वृत्तिर्वर्तते तया वृत्त्या तत्र व्यवहारः क्रियते हे अयं दुष्टः नष्टः अयं यदि वदति चेत् नष्टः कथं नष्टः वदति चेत् अयम् इति कथं सः पूर्वं बहून् जनान् पीडितवान् इदानीं सः नष्टः तस्य पूर्ववृत्तेः स्वीकारं कृत्वा तत्र नष्टः इति प्रयोगः क्रियते घटः नश्यति अत्र नाशानुकूला क्रिया अपि घटे तस्य यत् फलं वर्तते तस्य बहिः स्थापनं तस्य अनादरणम् इति फलमपि कुत्र भवति घटे एव भवति अतः नश अदर्शने अयं धातुः अकर्मकः वर्तते सकर्मकः धातुः कीदृशः वर्तते फल व्यधिकरणव्यापारवाचकः तत्र उदाहरणं प्रसिद्धं वर्तते चैत्रः तण्डुलान् पचति पच धातोः अपि अर्थद्वयं फलं व्यापारश्च पच धातोः अर्थस्वरूपव्यापारः कः तण्डुलानां पाकः यदा कर्तव्यः तत्र व्यापारः कीदृशः भवति अग्नेः प्रज्वालनं तदुपरि स्थाल्याः स्थापनं
तस्मिन् जलप्रक्षेपकरणं तदनन्तरं तत्र तण्डुलानां प्रक्षालनं कृत्वा तन्मध्ये प्रक्षेपणम् इति इत्यादीनि यानि कर्माणि भवन्ति वा इत्याद्याः याः क्रियाः ताः एव किं वर्तन्ते पच धातोः अर्थभूतः व्यापारः सपच धातोः अर्थभूतः व्यापारः वर्तते पाकानुकूलव्यापारः पाकः वर्तते फलं पाकः इत्युक्ते सिद्धता विक्लिप्तिः तद्यद् भवति पूर्वं तण्डुले यथा कठोरता आसीत् इदानीं मृदुता वर्तते सा मृदुता एव किं भवति पच धातु अर्थभूतं फलं ज्ञायते एतत् फलं कुत्र वर्तते पक्वता कुत्र भवति तण्डुलेषु पक्वता कुत्र भवति तण्डुलेषु मृदुता तण्डुलेषु वर्तते किन्तु तण्डुलेषु या मृदुता वर्तते तदनुकूलः व्यापारः कुत्र भवति चैत्रे भवति पाकक्रियां चैत्रः करोति तत्र स्थापनादिकम् प्रज्वालनादिकं चैत्रः करोति व्यापारः चैत्रे वर्तते फलं तण्डुले भवति इत्युक्ते फलं व्यापारश्च अनयोः उभयोः अधिकरणं समानं वर्तते भिन्नम् अधिकरणं वर्तते फलापेक्षया व्यापारस्य अधिकरणं भिन्नम् इत्युक्ते व्यापारः फलापेक्षया भिन्नाधिकरणवृत्तिर्वर्तते यः भिन्न अधिकरणे विद्यते यः भिन्न अधिकरणे विद्यते तद्भवति व्यधिकरणं तदधिकरणवृत्तित्वं समानाधिकरणत्वं तद्भिन्नाधिकरणवृत्तित्वं व्यधिकरणत्वं व्यापारः कुत्र वर्तते चैत्रे फलं कुत्र वर्तते तण्डुलेषु फलस्य व्यापारस्य अधिकरणं समानम् अस्ति न वा चालय स्मशृणु फलस्य व्यापारस्य अधिकरणं समानं वर्तते नास्ति अधिकरणं भिन्नं वर्तते फलस्य अधिकरणं किं तण्डुलः फलस्य अधिकरणं व्यापारस्य अधिकरणं व्यापारः कुत्र भवति तण्डुलः एव स्थालीं स्थापयति अग्निं प्रज्वालयति तन्मध्ये प्रक्षिपति कूर्दनं करोति जलस्य उष्णता यदा भवति तदा तण्डुलः एव तत्र आत्महत्यां कुर्वन्ति कः करोति व्यापारः किं तत्र यावत् एतावत् स्मरणस्य विचारस्य का आवश्यकता वर्तते चैत्रः करोति पाकानुकूलः व्यापारः कुत्र भवति चैत्रे भवति तर्हि व्यापारस्य अधिकरणं चैत्रः फलस्य अधिकरणं तण्डुलः उभयोः अधिकरणं समानं वर्तते भिन्नाधिकरणं वर्तते फलस्य अपेक्षया भिन्नाधिकरणं किं वर्तते भिन्नाधिकरणं चैत्रः फलस्य अधिकरण अपेक्षया भिन्नाधिकरणं चैत्रः वर्तते तस्मिन् भिन्नाधिकरणे कः विद्यमानः वर्तते व्यापारः फलापेक्षया भिन्नाधिकरणे विद्यमानः कः व्यापारः यः फलापेक्षया भिन्नाधिकरणे विद्यमानः वर्तते सः भवति फलव्यधिकरणः सः किं भवति फलव्यधिकरणः फलव्यधिकरणः कः व्यापारः फलापेक्षा भिन्नम् अधिकरणं किं चैत्रः फलापेक्षया भिन्नम् अधिकरणं चैत्रं वर्तते फलापेक्षया भिन्नाधिकरणे वृत्तिः व्यापारः वर्तते तर्हि फलव्यधिकरणः कः व्यापारः भिन्नाधिकरणवृत्तित्वं व्यधिकरणत्वं फलव्यधिकरणः व्यापारः वर्तते तस्य व्यापारस्य वाचकः यः पच धातुर्वर्तते स भवति सकर्मकः फलव्यधिकरणव्यापारवाचकः तत्र धर्मः तिष्ठति वाचकत्वं फलव्यधिकरणव्यापारवाचकत्वं सकर्मकत्वम् इति पच धातवः अस्ति न वा वर्तते तथैव चैत्रः काष्ठं भिनत्ति चैत्रः काष्ठं भेदनानुकूलक्रिया कुत्र भवति चैत्रे भवति भेदनक्रियाया फलं किं
द्वैधी भावः काष्ठयो द्विधा भवनं, द्विधा भवनं काष्ठे वर्तते, तदनुकूलव्यापारः चैत्रे वर्तते। फलस्य अधिकरणं भिन्नं, व्यापारस्य अधिकरणं भिन्नम्, अतः इयमपि क्रिया सकर्मिका वर्तते। अस्य वाचकः धातुः सकर्मकः वर्तते इति सर्वत्र तत्र दर्शनं न भवति सम्यक्तया। निजन्तस्थले तु सर्वत्र भवति सकर्मकतायाः दर्शनम्। अग्निः पटं प्रज्वालयति वा अग्निः पटं दहति, अग्निः पटं दहति। अत्र दहनानुकूलव्यापारः कुत्र वर्तते? अग्नौ वर्तते। तत्र तस्य फलं कुत्र भवति? पटे भवति। पटस्य नाशः भवति, तस्य फलं वर्तते, फलं वर्तते पटे, व्यापारः भवति अग्नौ इति। अनेन प्रकारेण फलापेक्षया भिन्नाधिकरणवृत्तिः व्यापारस्य वाचकभूताः यावन्तः धातवः ते सर्वे धातवः सकर्मकाः। तेभ्यश्च धातुभ्यः कर्मणि लकाराः भवन्ति, कर्मवाच्ये लकाराः भवन्ति। यदि च धातुः अकर्मकः वर्तते तर्हि तस्मात् धातोः भाववाच्ये लकाराः भवन्ति। यथा वयं सर्वदा भूधातोः एव विचारं कुर्मः, यतः अस्माकं प्रथमः धातुर्वर्तते भूधातुः। सर्वेषु गणेषु प्रथमः गणः वर्तते भ्वादिगणः, तत्रापि प्रथमः धातुर्वर्तते भूधातुः। सर्वेषां धातूनां प्रतिनिधिरूपः अयं धातुर्वर्तते। भूधातुः सकर्मकः अस्ति अकर्मकः वा? अकर्मकः वर्तते। भूसत्तायाम् आत्मधारणानुकूलव्यापारः भवति, सत्ता घटः भवति। तत्र स्वस्य धारणायाः कृते अनुकूलः यः व्यापारः स घटे एव भवति। तस्य फलं घटः अस्ति इति पदप्रयोगः सः अपि कुत्र भवति? घटे एव। अस्तित्वस्य फलं किं भवति? स अस्ति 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 इति वयं तं वदामः। यथा वयं सम्प्रति विद्यमानाः, तर्हि तदा जनाः किं वदन्ति? अजयः अस्ति, सन्तोषः अस्ति, सागरः अस्ति, अहम् अस्मि इति। अस्तित्वं यदा वर्तते तदा अस्ति अस्ति इति पदप्रयोगः भवति। अत्र असधातोः वा भूधातोः अर्थद्वयं वर्तते, व्यापारः फलञ्च। व्यापारः कुत्र भवति? व्यापारः इत्युक्ते आत्मधारणानुकूलव्यापारः। वयं सर्वे स्वात्मानं धारयामः न वा? सम्प्रति धारयामः। यदा वयं मृताः भवामः तर्हि यद् अस्माकं किं वर्तते ग्रीवा, सा तथैव वक्रा भविष्यति। वयम् अनेन प्रकारेण उपवेष्टुं समर्थाः न भविष्यामः। आत्मधारणानुकूलव्यापारः अस्मासु एव भवति, सम्प्रति भवति न वा? भवति। तस्य फलं सर्वे जनाः सन्ति सन्ति इति वदन्ति। वयमपि स्वात्मानम् अहम् अस्मि इति अनुभवं कुर्मः। एतत् फलम् अपि अस्मासु एव वर्तते न वा? वर्तते न वा? अतः अयं भूधातुः फलसमानाधिकरणव्यापारवाचकः वर्तते। फलसमानाधिकरणव्यापारवाचकः वर्तते। सत्तार्थकाः धातवः अकर्मकाः सन्ति। अस्मात् धातोः लकारः कस्मिन् अर्थे भवति? भावे कर्तरि च। कर्तरि तु लकाराणां विचारं वयं कृतवन्तः, भावे लकारस्य विचारः कर्तव्यः। भूधातोः भाववाच्ये यदा लकाराः भवन्ति, पश्यन्तु, भू धातोः भाववाच्ये लकारे कर्तव्ये सति आत्मनेपदं भवति। आत्मनेपदे अपि पुरुषत्रयं। तत्र कः पुरुषः भवति? प्रथमपुरुषः एव भवति। मध्यमपुरुषः उत्तमपुरुषश्च न भवतः। तत्र युष्मदस्मद्भ्याम् एकार्थबोधकत्वाभावात् इति उक्तं पूर्वम्। अतः प्रथमपुरुषः एव भवति। प्रथमपुरुषे अपि द्विवचनं बहुवचनं न भवति, द्रव्यत्वाभावात्। तत्र द्विवचनमपि न भवति, बहुवचनमपि न भवति,
सामान्यतः एकवचनम् एव भवति। भाववाच्ये सर्वेभ्यः अकर्मकेभ्यः धातुभ्यः सामान्यतः प्रथमपुरुषस्य एकवचनम् एव भवति। अतः पश्यन्तु भू धातुर्वर्तते, अग्रे प्रथमपुरुषस्य त प्रत्ययः आगच्छति। पितात्मनेपदानां टेरे सूत्रेण तत्र एत्वं भवति भू ते इति स्थितौ सार्वधातुके यक् इति सूत्रेण मध्ये यक् प्रत्ययः भवति। भूयते किं रूपं जायते? भूयते। अग्रिमः अग्रे कथं चलति अयं धातुः? भूयते अग्रे अग्रे न चलति। अत्र द्विवचनं बहुवचनं मध्यमपुरुष उत्तमपुरुषः न भवति। भूयते एतावत् एव पर्यन्तम् अस्य चालनं भवति, अग्रे गतिर्न जायते। भूयते अत्र कारकाः भवन्ति न वा? भूयते इत्यत्र भाववाच्ये कर्ता कारकः भवितुं शक्नोति, कर्मकारकं नास्ति भाववाच्ये। अकर्मकः इत्यस्य अर्थः एव किं भवति? अविद्यमानं कर्म यस्य धातुः कर्म न विद्यते स धातुः अकर्मकः वर्तते। यस्य कर्म वर्तते स धातु सकर्मकः। इत्युक्ते सकर्मकधातुः गृहस्थी वर्तते, अकर्मकधातुः ब्रह्मचारी वर्तते, तस्य कर्म नास्ति। कर्मरहितः यः धातुः स अकर्मकः। कर्म भिन्न भिन्नः ये कारकाः ते भवन्ति न वा? अत्र भवितुं शक्नुवन्ति तानि सर्वाणि कारकाणि। केन भूयते? घटेन भूयते। तत्र किं घटेन इति तु कर्ता एव भवति, किन्तु करणमपि तत्र भवितुं शक्नोति। दण्डेन नश्यते न वा? नाश क्रियते अयम् अर्थः तु नास्ति। तत्र करणस्य अन्वयः कीदृशः कर्तव्यः ईषत् चिन्तनीयः भवेत्। बालकः क्रीडति यथा भवति न वा? अकर्मकधातुर्वर्तते। बालकः केन क्रीडति? कन्दुकेन क्रीडति। तत्र कर्म तु भवितुं शक्नोति, करणं तु भवितुं शक्नोति, कर्म नास्ति तत्र। बालकः क्रीडति, कन्दुकेन क्रीडति। अस्मिन् विषये किं वर्तते? एषत् यदि वयम् अधिकमेव विचारं कुर्मः तर्हि समस्या जायते। सर्वत्र सकर्मकताया घटनमपि काठिन्येन भवति। यत्र क्रियया कश्चन वैशिष्ट्यं जायते कर्मणि किं भवति? वैशिष्ट्यं यत्र जायते तत्र एव किं भवति? सकर्मकता स्पष्टा भवति। यथा किं वर्तते? अहं घटं पश्यामि, अहं घटं पश्यामि। अत्र अयं वर्तते सकर्मकधातुः, किन्तु तत्र फलं किं, व्यापारः कः इति अनयोः विचारे सति ईषत् समस्या एव जायते। यतः अस्माकं दर्शनेन घटे कोऽपि विशेषः उत्पद्यते। अहं घटं पश्यामि, तेन घटे किं जातं? घटे किमपि न भवति। अहं घटं पश्यामि चेत् अहं घटं नाशयामि, तदा घटे विशेषः उत्पन्नः। घटः पूर्वं विद्यमानः, इदानीम् अविद्यमानः जातः। तो केवलम् अहं घटं पश्यामि, अत्र मम दर्शनेन घटे कोऽपि विशेषः न दृश्यते। तेन तत्र फलस्य अधिकरणः घटः वर्तते, व्यापारस्य अधिकरणम् अहमस्मि इत्यत्र समस्या उत्पन्ना भवति। कथं तत्र स्पष्टतया दर्शनं कारयितुं शक्यते? अत्र तण्डुलेषु स्पष्टता वर्तते, तत्र पक्वता भवति। यः चैत्रः वर्तते सः तदनुकूलः व्यापारं करोति, तदनुकूलं व्यापारं करोति। काष्ठे द्वैधिभावः भवति, तदनुकूलः व्यापारः चैत्रः करोति। इत्युक्ते यदि क्रियया कर्मणि विशेषः जायेत तत्र सकर्मकता स्पष्टा भवति, किन्तु यत्र कर्मणि विशेषः न जायते तत्र सकर्मकतायाः बोधः स्पष्टं न भवति। अस्तु, ततोपि वयं सम्प्रति सकर्म अकर्मक धातूनां विषये विचारं न कुर्मः। केवलं सकर्मकेभ्यः धातुभ्यः कर्मणि लकाराः, अकर्मकेभ्यः धातुभ्यः भावे लकाराः भवन्ति, अस्य विचारं कुर्मः। अयं वर्तते अकर्मकधातुः, अतः अस्मात् भावे लकाराः भवन्ति। भूयते इति जातं। किं पृष्टं भवान्? किं पृष्टवान् वा? वयं कथं विचारं कृतवन्तः? तदेव अहं वदन् आसम्।
यद् भूयते तर्हि केन भूयते? अत्र कर्ताकारकः अस्ति न वा? अस्ति। भवान् तु पृष्टवान् अत्र करणं भवति न वा? करणं तु भवत्येव अत्र अपि, किन्तु कर्मकारकम् अत्र नास्ति, कर्ता वर्तते। कर्तरी च प्रथमा विभक्तिर्न भवति अत्र, अत्रापि कर्मवाच्यवत् कर्तरी तृतीया विभक्तिरेव भवति। कर्तृकरणयोस् तृतीया, अनुक्ते कर्तरी तृतीया विभक्तिर्भवति। अत्र तिङ्गः वाच्यं किं वर्तते? भाववाच्यै तिङ्गः वाच्यं क्रिया वर्तते, भावः वर्तते, कर्ता वर्तते वा? अनुक्तः अस्ति न वा कर्ता? कर्तृवाच्ये कर्ता उक्तः वर्तते, इत्युक्ते तिङ्गः वाच्यभूतः कर्ता। अत्र तिङ् प्रत्ययस्य वाच्यः कर्ता नास्ति, इलकारस्य वाच्यः कर्ता न वर्तते। वाच्यः नास्ति इत्युक्ते अनुक्तः वर्तते, उक्तः न वर्तते। अनुक्ते कर्तरि तृतीया विभक्तिर्भवति। अतः भूयते, केन भूयते? मया भूयते, त्वया भूयते, अन्येन भूयते, सर्वेण भूयते, सर्वैः भूयते, अवाभ्यां भूयते, युवाभ्यां भूयते। तत्र वाक्यं लिखितं त्वया मया अन्यैश्च भूयते इति भवति। ज्ञातम् एतत् वाक्यम्? अग्रे चलामः वयं। भूधातोः यदा लिट् लकारस्य प्रयोगं वयं कुर्मः भाववाच्ये, धातुर्वर्तते भू, अग्रे प्रत्ययः भवति लिट् लकारस्य, तत्र त प्रत्ययः वर्तते। लिटस्तझयो रेशिरेत् सूत्रेण अत्र एष् इति आदेशः भवति त प्रत्ययस्य स्थाने, भू एष् इति वर्तते। तत्र भुवो बुक् लुङ् लिटोः इति सूत्रेण बुक् आगमः भवति, भुव इति जातं। भुव ए इति स्थितौ लिटि धातुरणभ्यासस्य इति सूत्रेण द्वित्वं भवति। भुव भुव ए हलादिः शेषः, भू भुव ए इति स्थितिः। तदनन्तरं ह्रस्वः भवति, तदनन्तरं भवतेरः इति सूत्रेण अभ्यासस्य उकारस्य स्थाने अकारः भवति, भ भूव। तदनन्तरं अभ्यासे चर्च सूत्रेण भकारस्य स्थाने बकारः भवति, बभूव ए, बभू ए, बभूवे रूपं जातं, बभूवे। अत्र कर्ता कः वर्तते? तेन बभूवे, रामेण बभूवे, कृष्णेन बभूवे इति भवति। तत्र एकवचनस्य एव प्रयोगः। इदानीं लुट् लकारः कर्तव्यः। भूधातोः यदा लुट् लकारस्य प्रयोगं कुर्मः, धातुर्वर्तते भू, अग्रे वर्तते ता, तास् प्रत्ययस्य ता, अग्रे डा, लुटः प्रथमस्य डारौ रसः, त प्रत्ययस्य स्थाने डा आदेशः भवति। डित्व सामर्थ्यात् अवश्यापि टेर् लोपे सति तकारावशिष्टः डा प्रत्ययस्य आकारं मिलित्वा ता प्रत्ययः भवति, भू ता। अयं धातु सेट् अनिट् वा? सेट् वर्तते। अतः अत्र किं भवति? आर्धातुकस्य सीड् वलादेः सूत्रेण ईड् आगमः भवति, भू इता इति स्थितिर्वर्तते। अत्र भाववाच्ये कर्मवाच्ये ये धातवः उपदेश अवस्थायाम् अजन्ताः सन्ति, ये धातु उपदेश अवस्थायाम् अजन्ताः सन्ति वा हन ग्रह दृश इति त्रयः अपि धातवः, अन्ये अपि अजन्ताः धातवः, तथा च अन्ये ये त्रय धातवः के हन ग्रह दृश इति एते ये त्रयः धातवः, तथा च ये अजन्तः धातवः, तेषां सर्वेषां धातूनां किं भवति? स्य प्रत्यये परे सति, सिच् प्रत्यये परे सति, सियुट् प्रत्यये परे सति, तास् प्रत्ययश्च परे सति इति एतेषु चतुर्षु प्रत्ययेषु परेषु सत्सु एतेषां धातूनां, एतेषाम् इत्युक्ते उपदेश अवस्थायाम् अजन्तानां धातूनां हन ग्रह दृश एतेषां च धातूनां किं भवति? भाववाच्ये कर्मवाच्ये वा चिन्वद् भावः भवति। किं भवति? चिन्वद् भावः भवति। चिन्वत् इत्युक्ते चिण् प्रत्यये परे सति यथा कार्याणि तथैव अत्रापि तादृशानि कार्याणि भवन्ति।
अपरञ्च एकं कार्यमत्र जायते ईडागमः अपि भवति। किं भवति अत्र? ईडागमः अपि भवति। अनेनैव सूत्रेण कार्यद्वयं क्रियते। जी चिन्वद्भावस्य अतिदेशः अपि क्रियते, ईडागमः अपि क्रियते। यदि धातुः अजन्तः वर्तते उपदेश अवस्थायां तर्हि तस्मात् धातोः ईडागमः भवत्येव। चिन्वद्भावपक्षे किं भवति? ईडागमः भवत्येव। अयं च चिन्वद्भावविकल्पेन भवति। चिन्वद्भावः कीदृशः भवति? विकल्पेन भवति। यस्मिन् पक्षे चिन्वद्भावो भवति तस्मिन् पक्षे ईडागमः अपि भवत्येव। किं वर्तते? एका परिभाषा अस्ति न वा? संनियोगशिष्टानां सह वा प्रवृत्तिः सह वा निवृत्तिः। चिन्वद्भावः ईडागमश्च एतत् कार्यद्वयं युगपत् विहितं वर्तते। संनियोगशिष्टम् इत्युक्ते सह विहितं यदि भवति कार्यद्वयं तदा तस्य कार्यद्वयस्य युगपत् प्रवृत्तिर्भवति, युगपत् निवृत्तिर्भवति। यदि कार्यद्वयं भवति चेत् सह एव भवति। यदि तन्मध्ये एकं कार्यं न भवति चेत् अपरं कार्यमपि न भवति। इति अत्र विचारः कर्तव्यः। केवलं सूत्रस्य अर्थं वयमद्य विचारितवन्तः। भूधातोः तास् प्रत्यये परे सति किं भवति? चिन्वद्भावः भवति विकल्पेन। चिन् प्रत्यये परे सति यथा कार्याणि तथैव अत्रापि भवन्ति। चिन् परे सति कानि कार्याणि भवन्ति? चिन् परे सति अजन्ताङ्गस्य वृद्धिर्भवति अचोर्णिति सूत्रेण। उपधायां यदि अकारः वर्तते तर्हि तस्य अतः उपधायाः सूत्रेण वृद्धिर्भवति। वृद्ध्यात्मकम् एकं कार्यम्। अपरं कार्यं किं भवति? चिन् परे सति आकारान्तस्य धातो युकागमः भवति। आतो युक् चिन् कृतोः इति सूत्रेण चिन् प्रत्यये परे सति युकागमः भवति। सः आगमः अत्रापि भविष्यति इति द्वितीयं कार्यम्। इति अनेन प्रकारेण अत्र कार्याणि चिन्तनीयानि। कार्यद्वयमेव सम्प्रति स्थापयन्तु भवन्तः। चिन् परे सति वृद्ध्यात्मकं कार्यं भवति न वा? तद् कार्यम् अत्रापि कर्तव्यम्। इत्युक्ते भूधातोः वृद्धिः कर्तव्या। भूधातोः वृद्धिः कर्तव्या। तथा च यदा चिन्वद्भावः भवति तत्रैव ईडागमपि भवति। धातुः तु पूर्वमेव सेट् वर्तते, ततोपि अनेन सूत्रेण स्वस्य ईडागमस्य विधानं क्रियते। तदा किं भवति? भूधातोः वृद्धिं कुर्वन्तु। भौ वृद्धौ सत्यां किं भवति? भौ। अग्रे तास ईडागमे सति इता, भौ इता। इदानीम् अनेन सूत्रेण ईडागमे सति पुनः आर्धातुकस्य वलादेः सूत्रेण ईडागमः भवति। इदानीं वलादित्वं नास्ति तास् प्रत्यये, सः अजादिः जातः। भौ इता एचो यवायावः सूत्रेण अवादेशे सति भाविता। चिन्वत्पक्षे किं रूपं जातं? भाविता। चिन्वद्भाव विकल्पेन भवति। यस्मिन् पक्षे चिन्वद्भावः न भवति तस्मिन् पक्षे स्थितिर्वर्तते भू ता। अत्र आर्धातुकस्य वलादेः सूत्रेण ईडागमः भवति। चिन्वद्भावः यदा न भवति तदा चिन्वद्भावेन सह य इट् आगच्छन् आसीत् स इदानीं न आगच्छति, सोऽपि निवर्तते। किन्तु अत्र पुनः आर्धातुकस्य वलादेः इति सूत्रेण ईडागमः भवति। जायते भू ता इत्यत्र ईडागमः केन सूत्रेण? आर्धधातुकस्य वलादेः सूत्रेण ईडागमः भवति। चिन्वद्भाव के अभावस्य अभावपक्षे, चिन्वद्भावे यस्मिन् पक्षे न भवति तस्य विचारः। भू इता सार्वधातुकार्धातुकयोः सूत्रेण गुणः भो। एचो यवायावः सूत्रेण अवादेशे सति भविता। चिन्वद्भावपक्षे भाविता, चिन्वद्भाव अभावपक्षे भविता। अनेनैव प्रकारेण लृट् लकारे अपि भाविष्यते भविष्यते। चिन्वद्भावपक्षे वृद्धिर्भवति भाविष्यते। चिन्वद् अभावपक्षे भविष्यते इति भवति। लोट् लकारे भूधातुः तां वर्तते अग्रे। सार्वधातुके यक् कृते सति भूयताम् जातम् एतत्। अग्रे लङ् लकारे भू तप्रत्ययः सार्वधातुके यक् लुङ् लिङ् दृङ् षोडुदात्तः अभूयत
लङ्लकारे अभूयत, विधिलिङ्लकारे भूय, या अग्रे वर्तते त। अत्र लिङ्गः सियुट् सूत्रेण सियुट् भवेत्, भवति सियुट्। सियुटः केवलम् ईकारे एव अवशिष्यते। लिङ्गः सलोपो नन्त्यस्य सूत्रेण भवति सार्वधातुकलिङ्लकार वर्तते। यकारस्य लोपो विर्वलि, ईकार अवशिष्टः। भूय ईत, भूय ईत, आद्गुणे सति भूयेत, भूयेत। स्वीट करे तो ये लगेगा ना? किं न सियुट् न अवशिष्यते तत्र। सियुटः सकारस्य तु लिङ्गः सलोपो नन्त्यस्य सूत्रेण लोपः भवति। तथैव एकदेशविकृते सत्यपि सर्वाणि कार्याणि न भवन्ति एकदेशे विकृते सति। यथा कश्चन खञ्जः जातः, सः पूर्वं तु खञ्जः नासीत्, तं वयम् एकदेशे विकृते सत्यपि सः खञ्जः नास्ति इति वदामः वा? यस्य श्वशुनः पुच्छं छिन्नं सः अछिन्नपुच्छ इति उच्यते वा? एकदेशे विकृते सति तादृशव्यवहारः क्रियते, किन्तु सर्वथा व्यवहारः न भवति। यत्र त्रुटिर्जाता तेन सह युक्तः वर्तते इति उच्यते वा? युक्तः नास्ति न वा? यस्य कस्यचित् नेत्रस्य भञ्जनं जातं, अपघातेन नेत्रः भग्नः, इदानीं सः नेत्रधारी इति उच्यते वा? न। एकदेशविकृते सति किं तत्र सः एव यः पूर्वं नेत्रधारी आसीत् स एव नेत्रधारी अयम् इति भवति? नेत्रवान् इति तत्र प्रयोगः न भवति। केवलम् आर्धातुकलकारेषु एव अस्य सूत्रस्य प्रवृत्तिः, न तु सार्वधातुकलकारे। सियुट् तत्र न वर्तते। अस्तु, सूत्रस्य उच्चारणं कृत्वा अत्रैव वयं स्थगयामः, समयः अधिकः अभवत्। स्य सिच् सियुट् तासिषु भावकर्मणोरुपदेशे क्षणग्रहदृशां वा चिन्वद् इट् च। भावकर्मणोरुपदेशे क्षणग्रहदृशां वा चिन्वद् इट् च। स्य सिट् सियुट् तासिषु सप्तमी विभक्ते बहुवचनं लम्बायमानं सूत्रं वर्तते। एकमेव सूत्रं पर्याप्तं कंठस्थीकरणाय। भावकर्मणोः इति सप्तमी विभक्ते द्विवचनम्, उपदेशे सप्तमी विभक्ते एकवचनम्, अज्झनग्रहदृशां षष्ठी विभक्तेः बहुवचनं, वा इति अव्ययं, चिन्वत् इति अव्ययम्, इट् इति प्रथमायाः एकवचनं, च इति अव्ययम्। सूत्रस्य अर्थं तु अहम् उक्तवान् एव। उपदेशे यो अच तदन्तानां हनादीनां च चिनी इव अंगकार्यं वा स्यात् स्यादिषु। उपदेश अवस्थायां यो अच वर्तते तदन्ताः ये धातवः, तथा च ये हनादयः धातवः वर्तन्ते, हन ग्रह दृश्, एतेषां धातूनां चिन्वद् भावः विकल्पेन स्यात्। इत्युक्ते चिनी इव अंगकार्यं विकल्पेन भवेत्। चिन् प्रत्यये परे सति यथा कार्याणि तथैव अत्रापि भवेयुः। कदा? स्यादिषु। स्य सिट् सियुट् तास् इति एतेषु प्रत्ययेषु परेषु सत्सु। तदपि कर्तृवाच्येन भावकर्मणोः गम्यमानयोः। यदा भाववाच्यं ज्ञायमानं वर्तते कर्मवाच्यं वा बोध्यं, कर्मवाच्यं वर्तते भाववाच्यं वा वर्तते, तदा एव भवति चिन्वद् भावः। तथा च अपरम् एकं कार्यं स्यादीनाम् इडागमश्च। स्य सिट् सियुट् तास् एतेषां चतुर्णां प्रत्ययानाम् इडागमोऽपि अनेनैव सूत्रेण विधीयते। इति कार्यद्वयं सूत्रेण क्रियते। सम्यक् प्रकारेण चिन्तनम् अस्य कुर्वन्तु। यदि काचन न्यूनता तिष्ठेत्, बोधः न भवेत् चेत् श्वः वयं पुनः विचारयिष्यामः एतत् सूत्रम्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।